अथ नवाधिकशततमः सर्गः। भ्रातरम् निहतम् दृष्ट्वा शयानम् निर्जितम् रणे शोकवेगपरीतात्मा विललाप विभीषणः। वीरविक्रान्तविख्यातप्रवीणनयकोविद महार्हशयनोपेत किं शेषे निहतो भुवि। निक्षिप्य दीर्घौ निश्चेष्टौ भुजावङ्गदभूषितौ मुकुटेनापवृत्तेन भास्कराकारवर्चसा। तदिदम् वीरसम्प्राप्तम् यन्मया पूर्वमीरितम् काममोहपरीतस्य यत्तन्न रुचितम् तव। यन्न दर्पात् प्रहस्तो वानेन्द्रजिन्नापरे जनाः न कुम्भकर्णोऽतिरथो नातिकायो नरान्तकः। न स्वयम् बहुमन्येथास्तस्योदर्कोऽयमागतः गतः सेतुः सुनीतानाम् गतो धर्मस्य विग्रहः। गतः सत्त्वस्य सङ्क्षेपः सुहस्तानाम् गतिर्गता। आदित्यः पतितो भूमौ मग्नस्तमसि चन्द्रमाः चित्रभानुः प्रशान्तार्चिर्व्यवसायो निरुद्यमः। अस्मिन्निपतिते वीरे भूमौ शस्त्रभृताम्बरे किं शेषमिह लोकस्य गतसत्त्वस्य सम्प्रति। रणे राक्षसशार्दूले प्रसुप्त इव पांसुषु धृतिप्रवालः प्रसभाग्र्यपुष्पस्तपोबलः शौर्यनिबद्धमूलः। रणे महान् राक्षसराजवृक्षः सम्मर्दितो राघवमारुतेन तेजो विषाणः कुलवंशवंशः कोपप्रसादापरगात्रहस्तः। इक्ष्वाकुसिंहावगृहीतदेहः स्वप्तः क्षितौ रावणगन्धहस्ती पराक्रमोत्साहविजृम्भितार्चिर्निःश्वासधूमः स्वबलप्रतापः। प्रतापवान् संयति राक्षसाग्निर्निर्वापितो रामपयोधरेण सिंहर्क्षलाङ्गूलककुद्विषाणः पराभिजिद्गन्धनगन्धवाहः। रक्षो वृषश्चापलकर्णचक्षुः क्षितीश्वरव्याघ्रहतो वसन्नः वदन्तम् हेतुमद्वाक्यम् परिदृष्टार्थनिश्चयम् रामः शोकसमाविष्टमित्युवाच विभीषणम्। नायम् विनष्टो निश्चेष्टः समरे चण्डविक्रमः अत्युन्नतमहोत्साहः पतितोऽयमशङ्कितः। नैवम् विनष्टाः शोचन्ते क्षत्रधर्मव्यवस्थिताः वृद्धिमाशम् समानाये निपतन्ति रणाजिरे। येन सेन्द्रास्त्रयो लोकास्त्रासितायुधि धीमता तस्मिन् कालसमायुक्ते न कालः परिशोचितुम्। नैकान्तविजयो युद्धे भूतपूर्वः कदाचन परैर्वाहन्यते वीरः परान् वाहन्ति संयुगे। इयम् हि पूर्वैः सन्दिष्टा गतिः क्षत्रियसम्मता क्षत्रियो निहतः सङ्ख्येन शोच्य इति निश्चयः। तदेवम् निश्चयम् दृष्ट्वा तत्त्वमास्थाय विज्वरः यदिहानन्तरम् कार्यम् कल्प्यम् तदनुचिन्तय तमुक्तवाक्यम् विक्रान्तम् राजपुत्रम् विभीषणः। उवाच शोकसन्तप्तो भ्रातुर्हितमनन्तरम् योऽयम् विमर्देष्वविभग्नपूर्वः सुरैः समस्तैरपि वासवेन भवन्तमासाद्य रणे विभग्नो वेलामिवासाद्य यथा समुद्रः। अनेन दत्तानि वनीपकेषु भुक्ताश्च भोगानि भृताश्च भृत्याः धनानि मित्रेषु समर्पितानि वैराण्यमित्रेषु च यापितानि। एषो हिताग्निश्च महातपाश्च वेदान्तकः कर्मसु चाग्र्यशूरः। एतस्य यत्प्रेतगतस्य कृत्यम् तत्कर्तुमिच्छामि तव प्रसादात्। स तस्य वाक्यैः करुणैर्महात्मा सम्बोधितः साधु विभीषणेन। आज्ञापयामास नरेन्द्रसूनुः स्वर्गीयमाधानमदीनसत्त्वः। मरणान्तानि वैराणि निर्वृत्तम् नः प्रयोजनम् क्रियतामस्य संस्कारो ममाप्येष यथा तव। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 9अधिकशततमः सर्गः।